यक्षप्रश्नः अनुवर्तनं प्रथमं। वर्णक्रमः कथाश्रावणं कृष्णवर्णे, वैशम्पायनजनमेजयसम्बद्धं रक्तवर्णे, सम्भाषणं नीलवर्णे, लेखिकावचनं हरितवर्णे। सः नकुलः विमलं जलं पश्यति। बकाः परिवारैः सह सन्ति इत्यपि पश्यति। जलं पातुम् इच्छति। तदा आकाशात् ध्वनिं शृणोति। हे तात, जलं मा पिब, एतत् मम जलम् अस्ति। हे माद्रेय, अहं प्रश्नान् पृच्छामि, उत्तराणि वद, अनन्तरं जलं पिब, नय च इति। नकुलः आकाशवाण्याः आज्ञां तिरस्करोति। पिपासा तु अधिका अस्ति। सः जलं पिबति, पीत्वा भूमौ पतति। बहुकालं प्रतीक्ष्य युधिष्ठिरः सहदेवं वदति। हे तात सहदेव, दीर्घः कालः अभवत्। तव अग्रजः नकुलः न आगतः। त्वं गच्छ, नकुलम् आनय, जलम् अपि आनय इति। सहदेवः तथा इति वदति। अनुवर्तिष्यते।